र तावता प्रजा प्रमानन्दम् परमसुकदा केवले द्वन्द्वालीव गहनसदृश सा त्वमसा एकं नित्यं विमलवचलनं सर्वदेशीभूतम् भावा গুণ রইদম সদ্গুলো আমি গুরু ব্রহ্ম গুরু রমেশ গুরু দেহ মহেশ গুরো শ্রী গুর হরিম শাস্ত্র শ্রী स्वाहात वोष वकी हम आज स्वर्ण महाराज यद्नेति आजम पवित्र परम स्नान श्री सद्गुरु स्वामी समर्थम दीवता व्यो नम घृत स्ना समर्पया घृत स्ना शुकुक स्नम समर्पया पूजा सर्वचारे

पदा विचक्रमे विष्णु गौरपादाव अतो धर्माणि दायत विष्णु कर्माणि पश्यत यतो रथानि पद्मते यत्र सयुज तदा तद् विष्णु परमा सदा प्रचयन्ति चूरा गिरी चतुरासन तद्विपासो विपन्धावो जागृवास समिन्दते विष्णयता परमपदम् ओ देव बाहुव्या कुर्वन्नहर्ता व्या मना च तेतसा श्रीयस वर्च शैद्र शैदा विलाय श्री सेनाध्याय ओर्यभुवस्पा शान्ति गौरगौरं करुणावतारं संसारसारं भुजे सदा वसन्त्ये हृदयारविन्द्रे भव भवामे चें नमामि श्री सद्गुरु स्वामी समर्थवारा देवताव्यो नमः भरपूरनिराजनं शङ्कर्षयामि ॐ पूर्णब्रह्माय विद्महे परमांसाय धीमहि अन्नं स्वामी प्रचोदयात् श्रीसद्गुरु स्वामी समर्थमारा देवताव्यो नमः पुष्पाञ्जलि समर्पयामि सद्गुरु स्वामी समर्चमारा देवताव्यो नमः प्रार्थना पूर्वं नमस्कारं करोमि हरि ओं तत्स हरिः ओं तत्स हरि ओम् तत्स